श्रीपूर्णबोध गुरुतीर्थपयोब्धिपारा कामारिमक्ष विषमाक्ष शिरस्पृशन्ति पूर्वोत्तरामिततरङ्गचरत्सु हंसा देवालिसेवितपराङ्घ्रि पयोजलग्ना जीवेशभेद गुणपूर्तिजगत्सु सत्त्व नीचोच्च भावमुखनक्रगणैः समेता दुर्वाद्यजापतिगिलैर्गुरुराघवेन्द्र वाग्देवता सरिदमुं विमलीकरोतु श्रीराघवेन्द्रः सकलप्रदाता स्वपादकञ्जद्वयभक्तिमद्भ्यः अघाद्रिसम्भेदनदृष्टिवज्रः क्षमासुरेन्द्रोऽवतु मां सदायम्। श्रीराघवेन्द्रो हरिपादकञ्ज निषेवणाल्लब्ध समस्तसम्पत् देवस्वभावो द्विविजद्रुमोऽयमिष्टप्रदो मे सततं स भूयात् भव्यस्वरूपो भवदुःखतूल सङ्घाग्निचर्य सुखधैर्यशाली समस्तदुष्टग्रहनिग्रहेषु दुरत्ययोपप्लव सिन्धुसेतुः निरस्तदोषो निरवध्यवेशः प्रत्यर्थिमूकत्व निदानभाषः विद्वत्परिज्ञेय महाविशेषो वाग्वैखरी निर्जित भव्यशेषः संतानसम्पत् परिशुद्धभक्ति विज्ञानवाग्देह सुपाठवादीन् दत्त्वा शरीरोत्थ समस्तदोषान् हत्वा सनोव्यात् गुरुराघवेन्द्रः यत्पादोदक सञ्चयः सुरनदी मुख्यापगासादिता संख्यानुत्तमपुण्यसङ्घविलसत् प्रख्यातपुण्यावहः दुस्तापत्रयनाशनो भुविमः वन्ध्यासुपुत्रप्रदो व्यङ्गस्वङ्गसमृद्धिदो ग्रहमः पापापहस्तं श्रये यत्पादकञ्जरजसा परिभूषिताङ्गा यत्पादपद्म मधुपायितमानसाये यत्पादपद्म परिकीर्तनजीर्णवाचः तद्दर्शनं दुरितकानन दावभूतम् सर्वतन्त्रस्वतन्त्रोऽसौ श्रीमध्वमतवर्धनः विजयीन्द्रकराब्जोत्थ सुधीन्द्रवरपुत्रकः श्रीराघवेन्द्रो यतिराट् गुरुर्मे स्याद्भयापहः ज्ञानभक्तिसुपुत्रायुर्यशश्री पुण्यवर्धनः प्रतिवादिजयस्वान्त भेदचिह्नादरो गुरुः सर्वविद्याप्रवीणोऽन्यो राघवेन्द्रान्न विद्यते अपरोक्षीकृतश्रीशः समुपेक्षितभावजः अपेक्षितप्रदातान्यो राघवेन्द्रान्न विद्यते दयादाक्षिण्यवैराग्य वाक्पाटवमुखाङ्कितः शापानुग्रहशक्तोऽन्यो राघवेन्द्रान्न विद्यते अज्ञानविस्मृतिभ्रान्ति
संशयापस्मृतिक्षयाः तन्द्राकम्पवचकौण्ठ्य मुखाये चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः। दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः। श्रीराघवेन्द्राय नमः इत्यष्टाक्षरमन्त्रतः जपिताद्भावितान्नित्यम् इष्टार्थास्युर्न संशयः। हन्तु न कायजान् दोषान् आत्मात्मीयसमुद्भवान् सर्वानपि पुमर्थांश्च ददातु गुरुरात्मवित्। इति कालत्रये नित्यं प्रार्थनां यः करोति सः इहामुत्राप्तसर्वेष्टो मोदते नात्र संशयः। अगम्यमहिमा लोके राघवेन्द्रो महायशाः। दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः। श्रीराघवेन्द्राय नमः इत्यष्टाक्षरमन्त्रतः जपिताद्भावितान्नित्यम् इष्टार्थास्युर्न संशयः। हन्तु न कायजान् दोषान् आत्मात्मीयसमुद्भवान् सर्वानपि पुमर्थांश्च ददातु गुरुरात्मवित्। इति कालत्रये नित्यं प्रार्थनां यः करोति सः इहामुत्राप्तसर्वेष्टो मोदते नात्र संशयः। अगम्यमहिमा लोके राघवेन्द्रो महायशाः। नानाविभ्रमदुर्भ्रमे मितभयस्तोमादिभेनोत्कटे दुःखोत्कृष्टविषयसमुद्धरगुरो मामग्नरूपं सदा। राघवेन्द्रगुरुस्तोत्रं यः पठेद् भक्तिपूर्वकं तस्य कुष्ठादिरोगाणां निवृत्तिस्त्वरया भवेत्। अन्धोऽपि दिव्यदृष्टिः स्यात् देडमूकोऽपि वाक्पतिः पूर्णसम्पत्तिः स्तोत्रस्यास्य जपाद् भवेत्। यः पिबेज्जलमेतेन स्तोत्रेणैवाभिमन्त्रितं तस्य कुक्षिगता दोषाः सर्वे नश्यन्ति तत्क्षणात्। यद्वृन्दावनमासाद्य पङ्गुः खञ्जोऽपि वा जनः स्तोत्रेणानेन यः कुर्यात् प्रदक्षिणनमस्कृतिः स जङ्घालो भवेदेव गुरुराजप्रसादतः। सोमसूर्योपरागे च पुष्यार्कादिसमागमे योऽनुत्तममिदं स्तोत्रम् अष्टोत्तरशतं जपेत् भूतप्रेतपिशाचादि पीडा तस्य न जायते। एतत् स्तोत्रं समुच्चार्य गुरोर्वृन्दावनान्तिके दीपसंयोजनाद् ज्ञानं पुत्रलाभो भवेद्ध्रुवम्। परवादिजयो दिव्यज्ञानभक्त्यादिवर्धनं सर्वाभीष्टप्रवृद्धिः स्यान्नात्र कार्या विचारणा। राजचोरमहाव्याघ्र सर्पनक्रादिपीडनं न जायतेऽस्य स्तोत्रस्य प्रभावान्नात्र संशयः। यो भक्त्या गुरुराघवेन्द्रचरणद्वन्द्वं स्मरन् यः पठेत् स्तोत्रं दिव्यमिदं